श्रीहनुमत्ताण्डवस्तोत्रं ध्यानं वन्दे सिन्दूरवर्णवं लोहिताम्बरभूषितं रक्ताङ्गरागशोभाढ्यं शोणां पुच्छं कपीश्वरम् स्तोत्रपाठ भजे समीरनन्दनं सुभक्तचित्तरञ्जनं दिनेशरूपभक्षकं समस्तभक्तरक्षकम् सुकण्ठकार्यसाधकं विपक्षपक्षबाधकं समुद्रपारगामिनं नमामि सिद्धकामिनं सुशङ्कितं सुकण्ठभुक्तवानयोहितं वचस्वमाशु धैर्यमाशु यात्रवो भयं कदापि न इति प्लवङ्गनाथ भाषितं निशम्यवान् राधिनाथ आपशं तदा स रामदूत आश्रय सुदीर्घबाहुलोचनेन पुच्छगुच्छशोभिना भुजद्वयेन सोदरीं निजासयग्ममास्थितो क्रतो हि कौसलाधिपो कपीशराजसन्निधौ विदेहजेशलक्ष्मणो समे शिवं करोत्वरम् सुशब्दशास्त्रपारगं विलोक्य रामचन्द्रमा कपीशनाथसेवकं समस्तनीतिमार्गगम् प्रशस्य लक्ष्मणं प्रति प्रलम्बबाहुभूषितः कपीन्द्रसव्यमाकरोत् स्वकार्यसाधकः प्रभु प्रचण्डवेगधारिणं नगेन्द्रगर्वहारिणं फणीशमात्रगर्वहृदयदृशास्य वासनाशकृत् विभीषणेन संकर्द्यदेहजातिता बृहत् सुकण्ठकार्यसाधकं नमामि यादुद्धृतम् नमामि पुष्पमौलिनं सुवर्णवर्णधारिणं गदायुधेन पूषितं किरीटकुण्डलान्वितं सुपुच्छगुच्छतुच्छलङ्कदाहकं सुनायकं विपक्षपक्षराक्षसेन्द्र सर्ववंशनाशकम् रघुत्तमस्य सेवकं नमामि लक्ष्मणप्रियं दिनेशवंशभूषणस्य मुद्रिकाप्रदर्शकम् विदेहजातिशोकतापहारिणं प्रहारिणं सुसूक्ष्मरूपधारिणं नमामि दीर्घरूपिणम् नभस्वदात्मजेन भास्वता कृता महासहायता यया द्वयो हितं यभूत्सुकृतः सुकण्ठ आपतारकं रघुत्तमो विदेहजां निपात्यवालिनं प्रभुस्ततो दशाननं खलम् इमं स्तवं कुजे हि यः पठेत् सुचेत्सना नरः कपीशनाथसेवको भुनक्ति सर्वसम्पदः प्लवङ्गराजसात्कृपापताक्षभाजनः सदा न शत्रुतो भयं भवेत् कदापि तस्य नोत्सवः नेत्राङ्गनन्दधरणिवत्सरे अनङ्गवासरे लोकेश्वराखे भट्टेन हनुमत्ताण्डवकृतम् इति श्री हनुमत्ताण्डवस्तोत्रं सम्पूर्णम्।